एवं मे सुतं परभावन्तं पुरीशं मङ्गलानिकसर्वसो यन्नं परिपुच्छति तं सुनोमवाखोतावा असन्तस्सापि यो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम् नित्यशीली सभाशीली अनुत्थत च यो नारो अलसकुकोढपन्ननो तं परभवतो मुखम् यो मतरं पीतरं वा जिन्नाकं गतयोपानं पौसन्तो न भारति तं परभवतो मुखम् यो ब्रह्माणं वा समनं वा अन्नं वापि वनिपकं मुसावदेन वंसेति तं परभवतो मुखम् बहुबन्धे च सम्पन्ने अनपाने च भोजने अतनम् उपजीवेति तं परभवतो मुखम् असन्तस्सापि यो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम् धुत्तो सुरधुत्तो अक्खाधुत्तो चायो नरो लड्ढं लड्ढं विनाशेति तं परभवतो मुखम् शहीदरे असन्तुतो वेसियसु पडुस्सति दिससु परदरिमेषु तं परभवतो मुखम् अतितायब्बानो पोसो अनितितिं वरुत्थानिं तस्सायस्सनसुप्पातीतं परभवतो मुखम् इस्सरसा विमानिसा कोथन्नसा सपादा निक्कं विगतं पक्युपत्थितं तं परभवतो मुखम् मित्तडुब्भियसन्तोषो थद्धो अतिमनिनारो सङ्गहं नधिगच्छति तं परभवतो मुखम् असन्तस्सापि यो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम् एते परभव उत्तामयवो ये पकसिता न चक्ष परभव होति कम्मन परभव होति परभावन्तं पुरीशं मङ्गलानिकसर्वसो यन्नं परिपुच्छति तं सुनोमवाखोतावा असन्तस्सापि यो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम् नित्यशीली सभाशीली अनुत्थत च यो नारो अलसकुकोधपन्ननो तं परभवतो मुखम्
यो मतरं पितरं वा जिन्नकं गतयो बाणं पूसन्तु न भारतीतं परभवतु मुखं यो ब्राह्मणं वा समनं वा अन्नं वापि वनिबाकं मुसवादेन वञ्चेति तं परभवतु मुखम् बहुभण्डे च सम्पन्ने अनपाने च भोजने अत्तानमुपजीवेति तं परभवतु मुखम् असन्तस्य पियो होति सन्तेन कुरुते पियम् असतं धम्मं रोचेति तं परभवतु मुखम् इति धुत्तो सुरधुत्तो अक्खाधुत्तो चायो नारु लड्ढं लड्ढं विनाशेति तं परभवतु मुखम् श्रीधरे असन्तुष्टो वेसियसु पडुसति दिशसु पारडडिमेषु तं परभवतु मुखम् अतितायोपनोपोषु अनितितिं वरुत्थानिं तस्सनसुपाति तं परभवतु मुखम् ईश्वरस्य विमानि स कुधन्नस्य सब्बदा नित्यं विगतं पच्युपत्थितं तं परभवतु मुखम् नित्तडुभियसन्तोषो धद्धोऽतिमनिनारो सङ्गहं नधिगच्छति तं परभवतु मुखम् असन्तस्य पियो होति सन्तेन कुरुते पियम् असतं धम्मं रोचेति तं परभवतु मुखम् एते परभवा उत्तमायवो ये पकासितन जज्ज परभवो होति कम्मन परभवो होति एवं निसूतं परभवन्तं पुरिसम् मङ्गलानि कसबसोयन्नं परिपुच्छति तं सुनोम वा खोतवा असन्तस्य पियो होति सन्तेन कुरुते पियम् असतं धम्मं रोचेति तं परभवतु मुखम् निद्राशीली सभाशीली अनुत्थत च यो नारो अलसकुक्कुद्धपन्नानो तं परभवतु मुखम् यो मत्तरं पितरं वा जिन्नकं गतयो वनं बहुसन्तो न भारती तं परभवतु मुखम् यो भ्रमणं वा समनं वा अन्नं वापि वनिबाकं मुसवादेन वंशेति तं परभवतु मुखम् बहुभण्डे च सम्पन्ने अनपाने च भोजने अत्तानमुपजीवेति तं परभवतु मुखम् असन्तस्य पियो होति सन्तेन कुरुते पियम् अस्तं धम्मं रोचेति तं परभवतु मुखम् इत्थि धुत्तो सुरधुत्तो अक्खाधुत्तो चायो नरो
लड्ढं लड्ढं विनसेति तं परभवतु मुखम् ସେହି ଡରେ असन्तुष्टो वेशियासु पडुसति दिशसु परदरिमेषु तं परभवतु मुखम् अतितायोपानोपसो अनितितिं वरुत्थानिं तसैस्सना सुपातीतं परभवतु मुखम् ईशारसविमानिस कोढन्नस सब्बदनिकं विघतं पथ्युपत्थितं तं परभवतु मुखम् मिट्टाडुभि असन्तोषो थड्ढो अतिमनिनारो सङ्गाहं नदिगच्छति तं परभवतु मुखम् असन्तस्य पियो होति सन्तेन कुरुते पियम् असतं धम्मं रोचेति तं परभवतु मुखम् एते परभव उत्त मायावो ये पकसित न जक्षा परभव होति कं मान परभवो होति एवं मे सूतं परभवन्तं पुरीशं मङ्गलानि कसवसु यन्नं परिपूजति तं सुनोमवाखोथवा असन्तस्य पियो होति सन्तेन कुरुते पियम् असतं धम्मं रोचेति तं परभवतु मुखम् नित्यशीली सभाशीली अनुत्थता च यो नारो अलसकुकोधपन्नानो तं परभवतो मुखम् यो मतरं पितरं वा जिन्नाकं गतयो वनम् बाहुसन्तो न भरति तं परभवतो मुखम् यो व्रानं वा समनं वा अन्नं वापि वनिब्बकं सावदेन वञ्चिति तं परभवतो मुखम् बहुभन्दे च सम्पन्ने अनपने च भोजने अत्तानम् उपजीवेति तं परभवतो मुखम् असन्तस्य पियो होति सन्तेन कुरुते पियम् असतं धम्मं रोचेति तं परभवतु मुखम् इति धुत्तो सुरधुत्तो अक्खाधुत्तो चायो नारो लड्ढं लड्ढं विनाशिति तं परभवतो मुखम् शहीदरे असन्तुतो वेशियसु पडुसति दिशसु परदरिमेषु तं परभवतो मुखम् अतितायोपानोपोषो अनितितिं वरुत्थानिं तस्सैस्सन सुपातीतं परभवतो मुखम् ईश्वरस्सविमानि सा क्वधन्नसा सब्बदनिकं विघतं पक्षुपत्थितं तं परभवतो मुखम् मिट्टडुभि असन्तोषो थड्ढो अतिमानि नारो सङ्गहं नदिगच्छति तं परभवतो मुखम् असन्त
तस्सापि यो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतु मुखम् एते पराभव उत्तमयवो ये पकसिता न जच्च पराभवो होति कम्माना पराभवो होति एवं मे सूतं परभावन्तं पुरीशम् मङ्गलानि च सभासो यन्नं परिपुच्छति तं सुनोमवाखोतवा असन्तस्सपि यो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतु मुखम् नित्यशीली सभाशीली अनुत्थता च यो नरो अलसकुकोधपन्ननो तं परभवतु मुखम् यो मतरं पितारं फाजिन्नाकं गतयोब्बानं बहुसन्तो न भारति तं परभवतु मुखम् यो ब्राह्मणं वा समनं वा अन्नं वा पीवनिपाकं मुसवरेण वंसेति तं परभवतु मुखम् बाहुभन्दे च सम्पन्ने अनपाने च भोजने अत्तनम् उपजीवेति तं परभवतु मुखम् असन्तस्सापि यो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतु मुखम् धुत्तो सुरधुतो अखाधुत्तो चायो नारो लड्ढं लड्ढं विनाशेति तं परभवतु मुखम् शहीदरे असन्तुष्टो वेश्यसु पडुसति दिशसु परदरिमेषु तं परभवतु मुखम् अतितायोब्बानो पोसो अनितितिम्बरुत्थानिं तसायिस्सना सुप्पति तं परभवतु मुखम् इस्सारसविमानि सा कोदन्न सा सब्बदानिकं विगतं पट्युपत्थितं तं परभवतु मुखम् मिट्टदुःभियसन्तोषो थद्धो अतिमानी नारु सङ्गहं नदिगच्छति तं परभवतु मुखम् असन्तस्सापि यो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतु मुखम् एते पराभवा उत्तमयवो ये पकसिता न जच्च परभवो होति कम्मन परभवो होति एवं मे सूतं परभावन्तं पुरीशम्
मङ्गलानि कसपसुयन्नं परिपुच्छति तं सुनोमवाखोथव असन्तस्य पियो होति सन्तेन कुरुते पियम् असतं धम्मं रोचेति तं परभवतु मुखम् निड्ढशीली सभाशीली अनुत्थता च यो नारु अलसकुकोधपन्नानो तं परभवतो मुखम् यो मतरं पितारं वा जिन्नकं गतयो वनं पोसन्तो न भारति तं परभवतो मुखम् यो ब्रह्माणं वा समनं वा अन्नं वा पिबनिबखं मुसवादेन वञ्चेति तं परभवतो मुखम् बहुभन्दे च सम्पन्ने अनपाने च भोजने अत्तानम् उपजीवेति तं परभवतो मुखम् असन्तस्य पियो होति सन्तेन कुरुते पियम् असतं धम्मं रोचेति तं परभवतो मुखम् इत्थि धुत्तो सुरधुत्तो अक्खधुत्तो च यो नारो लड्ढं विनसेति तं परभवतो मुखम् शहिदरे असन्तुतो वेसियसु पडुसति दिशसु परदरिमेषु तं परभवतो मुखम् अतितायो बानो पोसो अनितितिं बरुत्थानिं तसायस्सना सुप्पाति तं परभवतो मुखम् ईश्वरस विमानिस कोढन्न स सप्पदनिकं विगतं पक्युपत्थितं तं परभवतो मुखम् निट्टाडुभ्भि असन्तोषो थद्धो अतिमनिनारो सङ्गाहं नधिगच्छति तं परभवतो मुखम् असन्तस्य पियो होति सन्तेन कुरुते पियम् असतं धम्मं रोचेति तं परभवतो मुखम् एते परभव उत्ता मायवो ये पकसीता न जच्च परभवो होति कम्मन परभवो होति एवं मे सुतं परभवन्तं पुरीशं मङ्गलानि कसपसुयन्नं परिपुच्छति तं सुनोमवाखोथव असन्तस्य पियो होति सन्तेन कुरुते पियम् असतं धम्मं रोचेति तं परभवतो मुखम् निड्ढशीली सभाशीली अनुत्थता च यो नारो अलसकोधपन्नानो तं परभवतो मुखम् यो मतरं पितरं वा जिन्नकं गतयोपनं बहुसन्तो न भरति तं परभवतो मुखम् यो भ्रमणं वा समनं वा अन्नं वा पिबनिबखं मुसवदिन वञ्चेति तं परभवतो मुखम् बहुवन्दे च सम्पन्ने हनपाने च भोजने अत्तनम् उपजीवति
परभवतो मुखम् असन्तस्सापि यो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम् इत्थि धुत्तो सुरधुत्तो अक्खधुत्तो चायो नारो लड्ढं लड्ढं विनसेति तं परभवतो मुखम् सेहिदारे असन्तुष्टो वेश्यसु पडुस्सति दिस्ससु परदरिमेषु तं परभवतो मुखम् अतितायोप्पानो पोसो अनितितिं वरुद्धानीं तसैसना सुपथि तं परभवतो मुखम् ईश्वरस्य विमानिसा कोधन्नसा सपदा निकं विगतं पत्युपत्थितं तं परभवतो मुखम् नित्यदुःखिया सन्तोषो तद्धोतिमनिनारो सङ्गहं नधिगच्छति तं परभवतो मुखम् असन्तस्सापि यो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम् एते पराभव उत्तमायावो ये प्रकाशिता न जच्च पराभवो होति कं मन पराभवो होति एवं मे सुतं परभवन्तं पुरीशम् मङ्गलानि कसपसो यन्नं परिपुच्छति तं सुनोमवाखोतवा असन्तस्सापि यो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम् नित्यशीली सभाशीली अनुत्थत च यो नारो अलसको गोधपन्ननो तं परभवतो मुखम् यो मतरं पीतारं वा जुन्नाकं गतयोपानम् आसन्तो न भारति तं परभवतो मुखम् यो ब्राह्मणं वा समनं वा अन्नं वा पिबनिबाकं मुसवादेन वञ्चेति तं परभवतो मुखम् बाहुभण्डे च सम्पन्ने अन्नपाने च भोजने अत्तनमुपजीवेति तं परभवतो मुखम् असन्तस्सापि यो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम् इत्थि धुत्तो सुरधुत्तो अक्खधुत्तो चायो नारो लड्ढं लड्ढं विनसेति तं परभवतो मुखम् सेहिदारे असन्तुष्टो वेश्यसु पडुस्सति दिस्ससु परदरिमेषु तं परभवतो मुखम् अतितायोब्बानो पोसो हनितिं वरुद्धानीं तसैसना सुपथि तं परभवतो मुखम्
पक्युपत्थितं तं परभवतो मुखम् मित्तदुःखियसन्तोषो दग्धो अतिमानी नारो सङ्गहं नधिगच्छति तं परभवतो मुखम् असन्तस्सपि यो होति सन्ते न कुरुते प्रियम् असतं ब्रह्मं रोचयति तं परभवतो मुखम् एते परभावा उत्तमयवो ये पकसित न जग्च परभावो होति कं मन परभावो होति एवं मे सूतं परभावन्तं पुरीशं माङ्गलानि कसपसुयानं परिपुच्छति तं सुनोमवाखोतवा असन्तस्सपि यो होति सन्ते न कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम् निद्राशीली सभाशीली अनुत्थत च यो नरो अलसकुक्रोधपन्नो तं परभवतो मुखम् यो मतरं पितरं वा जिन्नाकं गतयोपानं बहुसन्तो न भारति तं परभवतो मुखम् यो ब्रह्माणं वा समनं वा अन्नं वापि वनिपकं मुसावरेण वञ्चेति तं परभवतो मुखम् बहुभण्डे च सम्पन्ने अनपाने च भोजने अत्तानम् उपजीवेति तं परभवतो मुखम् असन्तस्सपि यो होति सन्ते न कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम् इत्थि धुत्तो सुरधुत्तो अक्खाधुत्तो च यो नरो लड्ढं विनाशति तं परभवतो मुखम् शहिदारे असन्तुष्टो वेश्यासु परुसति दिस्सासु परदरिमेषु तं परभवतो मुखम् अतितायोपानोपोषो अनितिं वरुत्थानिं तसैस्सना सुप्पति तं परभवतो मुखम् ईश्वरसा विमानेसा कोधन्नसा सपदा निक्कं विघतं पक्षुपत्थितं तं परभवतो मुखम् मित्तडुभि असन्तोषो थद्धो अतिमानी नारो सङ्गहं नधिगच्छति तं परभवतो मुखम् असन्तस्सपि यो होति सन्ते न कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम् एते पराभव उत्तमयवो ये पकसिता न जग्ग परभावो होति कं मन परभावो होति
ప్రభావంతం పూరిసం మంగళానిక సబసు యన్నం పరిపుచ్చతి తం సునోమవా ఖోతావా असन्तस्सापियो होति सन्तेन कुरुते पियम् असतं धम्मं रोचेति तं परभवतु मुखम् नित्याशीली सभाशीली अनुत्थता च यो नरो अलसकुकोधापन्नानो तं परभवतु मुखम् यो मतरं पितारं वा चिन्नकं गतयोब्बानं भोः सन्तो नाबारति तं परभवतु मुखम् यो ब्राह्मणं वा समनं वा अन्नं वापि वनिबाकं मुसावडेन वंसेति तं परभवतु मुखम् बहुभण्डे च सम्पन्ने अनपने च भोजने अत्तानम् उपजीवेति तं परभवतु मुखम् असन्तस्सापि यो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतु मुखम् इति धुत्तो सुरधुत्तो अखधुत्तो च यो नरो लब्धं विनाशेति तं परभवतु मुखम् सेहिधरे असन्तुष्टो वेश्यासु पडुसति तिससु परडरीमेषु तं परभवतु मुखम् अतितायोपानोपोसो अनितितिं वरुत्थानिं तस्सायिसाना सुप्पति तं परभवतु मुखम् इस्सरसा विमनेसा कोधन्नासा सप्पदा निकं विगतं पच्चुपत्थितं तं परभवतु मुखम् मित्तडुप्पी असन्तोषो थद्धो अतिमनिनारो सङ्गहं नधिगच्छति तं परभवतु मुखम् असन्तस्सापि यो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतु मुखम् एते पराभवा उत्तमया वो ये पकसिता न जग्च पराभवो होति कं मन परभावो होति एवं ईसूतं परभवन्तं पुरीसम् मङ्गलानि च सबसो यन्नं परिपुच्छति तं सुनोमवा होतावा असन्तस्सापि यो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतु मुखम् नित्याशीली सभाशीली अनुत्थता च यो नरो अरसको बोधापन्नानो तं
समानं वा अन्नं वा पीवनिपतं सावरेरावन्सेति तं पराभवातु मुहम् बहुभण्डे च सम्पन्ने अरापरे च भोजाने अत्तारम् उपाजीवेति तं पराभवातु असन्तः सपियो होति सन्तेन कुरुते प्रियम् असतं हम्मं न चेति तं पराभवातु मुहुम् तिथिघुट्टो सुराधुट्टो अक्खघुट्टो चायो नारो लत्थं लत्थं विनाशेति तं पराभवातु मुहुम् सेहिदरे असन्तुष्टो वेसिरासु परुसकी दिशासु परदारिवेषु तं पराभवातु मुहम् तद्गीतायो बनो पोसो अनिकी पिम्बरुत्खनिं तस्साई सना सुपति तं पराभवातु मुहम् ईश्वरस्यामिवानि च कुर्वन्नस्य सकदा नित्यं विगतं पच्युपत्थिता तं पराभवातु मुहम् मित्तदुःखिली असन्तोषो कथो अतिमानिनरो सङ्गहं नाधिगच्छति तं पराभवातु मुहुम् असन्तः सपियो होति सन्तेन कुरुते प्रियम् असतं धम्मं गच्छति
वनं वसवनं वनं वकिवनीपकम् मुसावगेना वंसेति तं परभवतो बहुभण्डजा परभवतो मुखम् अत्यन्तः सतियो होति संवेन कुरुते धियम् असतं हम्मं रोचेति तं परममुखम् विद्धिधुत्तो सुरभूतो अखधुत्तो चायो नारो लखं लखं विरासेति तं परभवतो मुखम् सहि दर्यासन्तोथो वेसिय सत्वदो सति जिससु परादरि मेसु तं परभवतो मुखम् अतीतायो बरोपोऽसो अनितिथिं वरुत्थानिं कस्सैस्सना सुपर्ति तं परभवतो मुखम् ईश्वरसविवानि सा पुधन्नस्स सपदा नित्यं विभजं पच्युपत्थितं तं परभवतो मुखम् मित्तदुःखी असन्तोषो ठठाठिमानि नारो सन्दहमधिगच्छति तं परभवतो मुखम् असन्दस्सतिरो होति सन्तेन कुरुते धियम् असतं हम्मं रोचेति तं परभवतो मुखम् एते परभवा उत्तमया वोये प्रकाशिता न जच्च परभवोति कमना एवं मे सुतं परभावन्तं पुरीसम् मङ्गलानि कासवासो यन्नं परिपुच्छति तं शृणोम वा खोतावा असन्तस्सपियो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम्
विद्याशीली सभाशीली अनुत्थत च यो नारो अलसकुकोधपन्नानो तं परभवतो मुखम् यो मतरं पीतारं वा जिन्नाकं गतयोपनं पौसन्तो न भारती तं परभवतो मुखम् यो ब्रह्मणं वा समनं वा अन्नं वापि वनिब्बकं मुसवादेन वञ्चेति तं परभवतो मुखम् बहुभण्डे च सम्पन्ने अनपाने च भोजने अत्तनम् उपजीवेति तं परभवतो मुखम् असन्तस्य प्रियो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम् इत्थि धुत्तो सुरधुत्तो अक्खधुत्तो च यो नारुलड्ढं लड्ढं विनशेति तं परभवतो मुखम् सेहिदरे असन्तुष्टो वेश्यासु परुषति दिशसु परदरिमेषु तं परभवतो मुखम् अतितयो बनोपोसो अनितितिम्बरुत्थानिं तसैस्सन सुप्पाति तं परभवतो मुखम् ईश्वरस्य विमानि सा कोधन्नस्य सबदा निकं विगतं पक्षुपथितं तं परभवतो मुखम् मित्तदुःखी असन्तोषोऽथो आत्मानि नारो सङ्गहं नधिगच्छति तं परभवतो मुखम् असन्तस्य प्रियो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम् एते पराभव तामयवो ये पकसि तान जक्ष परभवो होति कं मन परभवो होति एवं मे सूतं परभावन्तं पुरीशम् मङ्गलानि कसबसोऽन्नं परिपुच्छति तं सुनोमवाखोऽथवा असन्तस्य प्रियो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम् विद्याशीली सभाशीली अनुत्थत च यो नारो अलसकुकोधपन्नानो तं परभवतो मुखम् यो मतरं पीतारं वा जिन्नाकं गतयोपनं बाहुसन्तो न भारती तं परभवतो मुखम् यो ब्रह्मणं वा समनं वा अन्नं वापि वनिब्बकं मुसवादेन वञ्चेति तं परभवतो मुखम् बहुभण्डे च सम्पन्ने अनपाने च भोजने अत्तानम् उपजीवेति तं परभवतो मुखम् असन्तस्य प्रियो होति सन्तेन कुरुते
सुरधुत्तो अक्खाधुत्तो चायोनरो लड्ढं लड्ढं विनाश्यति तं परभवतो मुखम् सेहिदारे असन्तुत्तो वेश्यसु पडुस्सति दिस्ससु पारादरिमेषु तं परभवतो मुखम् अतितायोपनोपोसो अनितितिम्बरुत्थानिं थसैसाना सुप्पाति तं परभवतो मुखम् ईश्वरस्य विमानिसा कोधन्नस्य सब्बादा नित्यं विगतं पक्षुपत्थितं तं परभवतो मुखम् नित्ताडुभ्हि असन्तोषो थट्ठो अतिमनिनारो सङ्गाहं नधिगच्छति तं परभवतो मुखम् असन्तस्य पियो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम् एते परभव उत्तामयवो ये पकसिता न जग्ज परभवो होति खम्मान परभवो होति एवं मे सुतं परभवन्तं पुरीशं मङ्गलानि कसबसोयन्नं परिपुच्छति तं सुनोमवाखोतवा असन्तस्य पियो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम् नित्यशीली सभाशीली अनुत्थतचयो नरो अलसकुकोधापन्ननो तं परभवतो मुखम् यो मत्तरं पितरं वा जीनकं गतयोपनं बहुसन्तो न भारति तं परभवतो मुखम् यो ब्राह्मणं वा समनं वा अन्नं वा पिबनिपकं मुसवादेन वंसेति तं परभवतो मुखम् बहुभन्दे च सम्पन्ने अनपाने च भोजने अत्तनम् उपजीवेति तं परभवतो मुखम् असन्तस्य पियो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम् धुट्टो सुरधुट्टो अक्खधुट्टो चायो नरो लड्ढं लड्ढं विनाश्यति तं परभवतो मुखम् सेहिदारे असन्तुष्टो वेश्यसु पडुस्सति
दिशसु परदरिमेषु तं परभवतु मुखम् अतितायोपानोपोसो अनितितिम्बरुत्थानिं तसैस्सनसुत्पातितं तं परभवतु मुखम् ईश्वरस्य विमानिसा कोधन्नस्य सब्बदानिकं विगतं पत्युपत्थितं तं परभवतु मुखम् मिट्टडुब्भी असन्तोषो थद्धो अतिमनिनारो सङ्गहं नधिगच्छति तं परभवतु मुखम् असन्तस्य प्रियो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचति तं परभवतु मुखम् एते परभावा उत्तमायावो ये पकसिता न जक्ष परभव होति कम्मान परभव होति एवं मे सूतं परभावन्तं पुरीसम् मङ्गलानि कसबासो यन्नं परिपुच्छति तं सुनोमवाखोतवा असन्तस्य पियो होति सन्तेन कुरुते पियम् असतं धम्मं रोचेति तं परभवतु मुखम् मिद्दशीली सभाशीली अनुत्तत चयो नारो अलसकुकोधपन्ननो तं परभवतु मुखम् यो मत्तरं पितारं वाजिन्नकं गतयोपनं बहुसन्तो न भारति तं परभवतु मुखम् यो ब्रह्मणं वा समनं वा अन्नं वापि वनिबखं मुसवादेन वंसेति तं परभवतु मुखम् बहुभन्दे च सम्पन्ने अनपाने च भोजने अत्तानम् उपजीवेति तं परभवतु मुखम् असन्तस्य पियो होति सन्तेन कुरुते पियम् असतं धम्मं रोचेति तं परभवतु मुखम् इत्थिधुत्तो सुरधुत्तो अक्खाधुत्तो चयो नरो लद्धं लद्धं विनाशेति तं परभवतु मुखम् सेहिदारे असन्तुत्तो वेश्यासु पडुस्सति दिशसु परदरिमेषु तं परभवतु मुखम् अतितायोपानो पोसो अनितितिम्बरुत्थानिं तस्सैस्सनसुप्पति तं परभवतु मुखम् ईश्वरस्य विमानिसा क्रोधन्नस्य सब्बदानिकं विगतं पत्युपत्थितं तं परभवतु मुखम् मिट्टाडुब्भी असन्तोषो थद्धो अतिमानी नारो सङ्गहं नधिगच्छति तं परभवतु मुखम् असन्तस्य पियो होति सन्तेन कुरुते पियम् असतं धम्मं रोचेति तं परभवतु मुखम्
तस्यापि यो होति सन्तेन कुरुते पियम् असतं धम्मं रोचेति तं परभवतो मुखम् एते परभावा उत्तमयवो ये पकसिता न जक्का परभावो होति कम्मान परभावो होति सोयन्नं परिपुच्छति तं सुनुमावहोतावा असन्तस्सतियो होति सन्तेन कुरुते पियम् असतं धम्मं रोचेति तं परभवतो मुखम् नित्यसिरि परभवतो मुखम् यो मातरं पितरं वा जिन्नकं गतयो वनं बहु सन्तो न भारति तं परभवतो यो ब्रह्माणं वा समनं वा अन्नं वा पिबनिब्बतं मुसवरेण वंसेति तं परभवतो मुखम् बहुभन्दे च सम्पन्ने आनापाने च भोजने हत्तरम् उपजीवेति तं परभवतो मुखम् असन्तस्सतियो होति सन्तेन कुरुते पियम् असतं धम्मं रोचेति तं परभवतो मुखम् इत्थिधुत्तो सुरधुत्तो अक्खधुत्तो च
सब्बरा नित्यं विघतं पशुपथितम् तं परभवतो मोहम् नित्यदुःखी असन्तोषो धधोति अनिनारो सङ्गहं नधिगच्छति तं परभवतो असन्तस्सतियो होति सन्तेन कुरुते धियम् असतं धम्मं रोचेति तं परभवतो एते परघवा उत्तमायावये पकसिता न दच्च परभावो होति तुम्माना परभावो होति एवं मिसूथं हरभवन्तं पुरीशं मङ्गलनी च सवासो यन्नं परिपुच्छति तं सुनुमावहो तव असत्तसतियो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम् नित्यशीली सभशीली अनुत्थत
असतं धम्मं रोचेति तं परभवतो मुखम् इत्थेरुद्धो सुरधुद्धो अर्थघुद्धो चायो नारो लत्थं लत्थं विनाशेति तं परभवतोऽहम् सेहि दारे असङ्कुद्धो विसियासु पगुषति दिशासु परदरिवेषु तं परभवतोऽखम् अतीतायो परोपसो अनितिं वायुधनिं तस्यै सदासुपति तं परभवतो मुखम् सरस विमानी सा कुधन्नसा सब्बना नित्यं विधतं पच्युपथितं तं परभवतो मुखम् नित्यागुग्भिया सन्तोषो तथोतिमणिनरो सङ्गः नाभिगच्छति तं परभवतो मोहम् सन्तस्य प्रियो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवम् एते परभवभूतो मायावो एककासिता राजच्च परभवोति खम्मरा एवं मे सुतं परभावन्तं पुरीसम् मङ्गलानि कसवासोऽयन्नं परिपुच्छति तं सुनोमवाखोतवा असन्तस्सापि यो होति सन्तेन कुरुते प्रियम् असतं धम्मं रोचेति तं परभवतो मुखम् निदशीली सभाशीली अनुत्थत च यो नारो अलसको कोधपन्नानो तं परभवतो मुखम् यो मतरं पीतारं वा जिन्नकं गतयोपानं बहुसन्तो न भारति तं परभवतो मुखम् यो ब्राह्मणं वा समनं वा अन्नं वापि वनिबाकं मुसावादेन वंसेति तं परभवतो मुखम् बहुभण्डे च
सम्पन्ने अनापने च भोजने अत्तनमुपजीवेति तं परभवतो मुखम् भवतु मुखं शहीदार असन्तुष्टो वेश्या सुपदुस्सति दिशसु परदमीषु तं परभवतु मुखम् अतितायोब्बनोपोसो अनितितिं वरुत्थनिं तस्सैस्सन सुपातितं परभवतो मुखम् सरसविमानी सा गोधन्नस्य सब्बादानिकं विगतं पक्युपत्थितं तं परभवतो मुखम् मिट्टाडुभि असन्तो सुथठोऽधिमानी नारो सङ्गहं नधिगच्छति तं परभवतो मुखम् असन्तस्सापि यो होति सन्तेन कुरुते पियम् असतं धम्मं रोचेति तं परभवतो मुखम् एते परभवा उत्तमायावो ये पकसिता न जक्य परभवो होति कं मन परभवो होति एवं मे सुतं परभावन्तं पुरिसं मङ्गलानि कसबसोऽयन्नं परिपुच्छति तं सुनोमवाखोतवा असन्तस्सापि यो होति सन्तेन कुरुते पियम् असतं धम्मं रोचेति तं परभवतो मुखम् निद्राशीली सभाशीली अनुत्थतत्सयो नारो अलसकुकोढापन्नानो तं परभवतो मुखम् यो मतरं पितरं वा जिन्नकं गतयो बाणं बहुसन्तो न भारति तं परभवतो मुखम् यो ब्राह्मणं वा समनं वा अन्नं वा पीव निब्बकं मुसवदेन वञ्चेति तं परभवतो मुखम् बाहुबन्धे च सम्पन्ने अनपाने च भोजने अत्तनमुपजीवेति तं परभवतो मुखम् असन्तस्सापि यो होति सन्तेन कुरुते पिया असतं धम्मं रोचेति तं परभवतो मुखम् इत्थिधुत्तो सुरधुत्तो अक्खाधुत्तो च यो नरो लड्ढं लड्ढं विनाशेति तं परभवतो मुखम् सेहिदारे असन्तुष्टो वेश्यसु परुस्सति दिशसु परदरिमेषु तं परभवतो मुखम् अतितायोब्बनोपोसो अनितितिं वरुत्थनिं तस्सैस्सन सुपातितं परभवतो मुखम् इसरसविमानी सा कुठन्नसा सपदनिक्यं विगतं पक्योपत्थितं तं परभवतो
मुखम् मिट्टदुभ्हि असन्तो सुथद्धो अतिमानेनारो सङ्गहं नधिगच्छति तं परभवतु मुखम् असन्तस्सापि यो होति सन्तेन कुरुते प्रियम् असतं धम्ममरोचेति तं परभवतु मुखम् एते पराभव उत्ता मया वो ये पकसिता न जक्का परभव होति खम्माना परभव हो